श्रीवाराही कवचम्। अस्य श्रीवाराही कवचस्य त्रिलोचन ऋषिः, अनुष्टुप् छन्दः, श्रीवाराही देवता, ॐ बीजं, ग्लौं शक्तिः, स्वाहेति कीलकं, मम सर्वशत्रुनाशार्थे जपे विनियोगः। ध्यानं ध्यात्वेन्द्रनीलवर्णाभां चन्द्रसूर्याग्निलोचनां विधिविष्णुहरेन्द्रादिमातृभैरवसेवितां ज्वलन्मणिगणप्रोक्तमकुटामाविलम्बिताम् अस्त्रशस्त्राणि सर्वाणि तत्तत्कार्योचितानि च एतैः समस्यैर्विविधं बिभ्रतिं मुसलं हलं पात्वा हिंसां हि कवचं भुक्तिमुक्तिफलप्रदं पठे त्रिसन्ध्यं रक्षार्थं घोरशत्रुनिवृत्तिदं वार्ताली मे शिरः पातु घोराहि फालमुत्तमं नेत्रे वराहवदना पातु कर्णौ तथाञ्जनी ग्रहाणं मे रुन्धिनी पातु मुखं मे पातु जन्धिनी पातु मे मोहिनी जिह्वां स्तम्भिनी कन्धमादरात् स्कन्धौ मे पञ्चमी पातु भुजौ महिष वाहना सिंहारूढाकरौ पातु कुचौ कृष्णमृगाञ्चिता नाभिं च शङ्खिनी पातु पृष्ठदेशे तु चक्रिणी खड्गं पातु च कट्यां मे म्रेढं पातु च खेदिनी गुदं मे क्रोधिनी पातु जघनं स्तम्भिनी तथा चण्डोच्छन्दस्फुरुयुगं जानुनी शत्रुमर्दिनी जङ्गाद्वयं भद्रकाली महाकाली च गुल्फयोः पादयङ्गुलिपर्यन्तं पातु चोन्मत्तभैरवी सर्वाङ्गं मे सदा पातु कालसङ्कर्षिणी तथा युक्ता युक्ता स्थितं नित्यं सर्वपापात् प्रमुच्यते सर्वे समर्थ्य संयुक्तं भक्तरक्षणतत्परं समस्तदेवता सर्वं सव्यं विष्णुः पुरार्धने सर्वशत्रुविनाशाय शूलिना निर्मितं पुरा सर्वभक्तजनाश्रित्य सर्वविद्वेष संहतिः वाराही कवचं नित्यं त्रिसन्ध्यं ह्यः पठे नरः धाविधं भूतगणान् स्पृश्यन्ति कदाचन आपदृश्यत चोरादिग्रहदोषाश्च सम्भवाः माता पुत्रं यथा वत्सं धेनु वक्षेमलोचनं तथाङ्गमेव वाराही रक्षा रक्षति सर्वदा। इति श्रीवाराही कवचस्तोत्रं सम्पूर्णम्।